नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 47तमः श्लोकः अहमत्र पठामि। कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। अथ श्लोकस्य अस्य पदच्छेदः कर्मणि एव अधिकारः ते मा फलेषु कदाचन मा कर्मफलहेतुः अभूः मा ते सङ्गः अस्तु अकर्मणि। अनन्तरं श्लोकस्य अस्य अन्वयः कर्मणि एव ते अधिकारः फलेषु कदाचन मा त्वं कर्मफलहेतुः मा भूः अकर्मणि ते सङ्गः मा अस्तु। अतः परं श्लोकस्य अस्य सारांशः अहं पठामि, भवन्तः शृण्वन्तु। कर्मयोगस्य अतिप्रधानानि चतुस्तत्त्वानि श्लोकेऽस्मिन् भगवान् कृष्णः अर्जुनं प्रति उपदिशति। भो अर्जुन, कर्मयोगिनः ते कर्मनिर्वहणे एव अधिकारः अस्ति। कर्मफलविषये इच्छा कदाचित् न। फलेच्छया कर्मफलं किम् अस्ति इति चिन्ता न कर्तव्यं। कदाचित् कर्मविमुखः अपि न भूयाः। धन्यवादः।